अत ध्यानं प्रवक्ष्यामि शृणु सर्वांग सुंदरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपंचनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युथजालानि धारयन्तं भजाम्यहम् प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि मरकतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर ओं हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं
नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शन संहितायां श्रीरामचंद्रसीता प्रोत्कं श्रीपंचमुख हनुमत्कवचं संपूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुंदरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणं अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनं ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवं एतानि युधजालानि धारयन्तं भजाम्यहम् प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशांकशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षं आद्यं अनिशं मनसा स्मरामि मरकतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं
द्विवारं तु पठे नित्यं पुत्र पौत्रा प्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशंकरं षड्वारं च पठे नित्यं सर्वदेवावशंकरं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुंदरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवं एतानि युधजालानि धारयन्तं भजाम्यहम् प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षम् आद्यम् अनिशं
मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ओं हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वा मतले। यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वा मलता। इदं कवचं पठित्वात् महाकवच पठे नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं। नववारं पठे नित्यं राजभोगमवाप्युनात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुंदरी। यत्कृतं देवदेवेना ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं। बाहुभिः दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं। अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं। सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं। पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परम्। येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं। जगानसरसं तत्स्यात् सर्वशास्त्रहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं। मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं। बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भर
भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्यांबरधरं दिव्यगंधानुलेपनं सर्वाश्चर्यमयं देवं हनुमत् विश्वतो मुखं पंचास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशांकशिखरं कपिराजवर्यं पीतांबरादिमुकतैरूपशोभिताङ्गं पिंगाक्षं आद्यं अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ओं हरिमरकट मरकट मंत्रमिदं परिलिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशंकरं षड्वारं च पठे नित्यं सर्वदेवावशंकरं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकं। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोत्कं श्री पंचमुख हनुमत् कवचं संपूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांग सुंदरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिः दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणं अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनं। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनं। ऊर्ध्वं हयाननं घोरं
दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगान सरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युथजालानि धारयन्तं भजाम्यहम् प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम् पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम् अत ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं
भ्रुकुटीकुटिलेक्षणं अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनं पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताला ज्वररोगादिकृन्तनं ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वांगं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युथजालानि धारयन्तं भजाम्यहम् प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षं आद्यं अनिशं मनसा स्मरामि मरकतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं
श्री पंचमुख हनुमत कवचम संपूर्णम्। अत ध्यानम् प्रवक्ष्यामि शृणु सर्वांग सुंदरी यत्कृतं देवदेवेन ध्यानम् हनुमतः प्रियम्। पंचवक्त्रं महाभीमं त्रिपंचनयनैर्युतं बाहुभिः दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं। जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम्। एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं। पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशांकशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षं आद्यं अनिशं मनसा स्मरामि। मरकतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं
सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुंदरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणं अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवं एतानि युधजालानि धारयन्तं भजाम्यहम्। प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात्
महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगानिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशंकरं षड्वारं च पठे नित्यं सर्वदेवावशंकरं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्युनात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शन संहितायां श्रीरामचंद्र सीता प्रोत्कं श्री पंचमुख हनुमत् कवचं संपूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वांगसुंदरी यत्कृतं देवदेवेना ध्यानं हनुमतः प्रियं पंचवक्त्रं महाभीमं त्रिपंचनयनैर्युतं बाहुभिः दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणं अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनं उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनं ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वांगं पाशांकुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवं एतानि युधजालानि धारयन्तं भजाम्यहम् प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं शशांकशिखरं कपिराजवर्यं
पीताम्बरादिमुखतैरूपशोभिताङ्गम् पिङ्गाक्षम् आद्यम् अनिशम् मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ओं हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले। यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः। एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं। नववारं पठे नित्यं राजभोगमवाप्युनात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं। बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं। दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं। सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं। पातालसिंहवेताल ज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तःकरं परम्। येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं। जगानसरसं तत्स्यात् सर्वशास्त्रहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं। मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं।
बिंदीपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युथजालानि धारयन्तं भजाम्यहम्। प्रीतासनौपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतो मुखं पञ्चास्यं अच्युतं अनेक विचित्रवर्णावक्त्रं सशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्। पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाष्टुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिखियति लिखियति वामतले। यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं। द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनं। त्रिवारं च पठे नित्यं सर्वसमप्तकरं शुभम्। चतुर्वारं पठे नित्यं सर्वरोगानिवारणं। पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं। षड्वारं च पठे नित्यं सर्वदेवावशङ्करं। सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं। नववारं पठे नित्यं राजभोगमवाप्युनात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं। रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। कवचस्मतरणेनैव महाबलमवाप्नुयात्। सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अत ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी। यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणं। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतं अत्युग्रतेजवपुषं भीषणं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्त्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं
పాతాల సింహ వేతాల జ్వర రోగాది కృంతనం ఊర్ధ్వం హయాననం ఘోరం దానవాంతకరం పరం ఏన వక్త్రేన విప్రేంద్ర తారకఖ్యం మహాసురం జగాన సరసం తత్స్యాత్ సర్వశాస్త్ర హరం పరం ధ్యాత్వా పంచముఖం రుద్రం హనుమంతం దయానిధిం ఖడ్గం త్రిశూలం ఖట్వాంగం పాశాంకుశపర్వతం ముష్టిం కౌమదకీం వృక్షం ధారయంతం కమండలం బిందిపాలం జ్ఞానముద్రాం దశాభిమునిపుంగవం ఏతాని యుధజాలాని ధారయంతం భజామ్యహం ప్రీతాసనౌపవిష్టం తం సర్వాభరణభూషితం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం హనుమత్ విశ్వతో ముఖం పంచాస్యం అచ్యుతం అనేక విచిత్రవర్ణావక్త్రం శశాంకశిఖరం కపిరాజవర్యం పీతాంబరాదిముఖతైరూపశోభితాంగం పింగాక్షం ఆద్యం అనిశం మనసా స్మరామి మర్కతీశం మహోత్సాహం సర్వాష్ట్రుహరం పరం శత్రుసంహార మాం రక్ష శ్రీమన్నాపడనుద్ధర ఓం హరి మరకట మరకట మంత్రమిదం పరిలిఖియతి లిఖియతి వామతలి యది నశ్యతి నశ్యతి శత్రుకలాం యది ముంచతి ముంచతి వామలత ఇదం కవచం పఠిత్వాత్ మహాకవచ పఠే నరః ఏకవారం జపే స్తోత్రం సర్వశత్రు నివారణం ద్వివారం తు పఠే నిత్యం పుత్ర పౌత్ర ప్రవర్ధనం త్రివారం చ పఠే నిత్యం సర్వసమప్తకరం శుభం చతుర్వారం పఠే నిత్యం సర్వరోగానివారణం పంచవారం పఠే నిత్యం సర్వలోకవశంకరం షడ్వారం చ పఠే నిత్యం సర్వదేవావశంకరం సప్తవారం పఠే నిత్యం సర్వసౌభాగ్యదాయకం అష్టవారం పఠే నిత్యం మిష్టకామార్థసిద్ధిదం నవవారం పఠే నిత్యం రాజభోగమవాప్యునాత్ దశవారం పఠే నిత్యం త్రైలోక్యజ్ఞానదర్శనం రుద్రావృత్తిం పఠే నిత్యం సర్వసిద్ధిర్భవేర్ధ్రువం కవచస్మతరణేనైవ మహాబలమవాప్రుయాత్ సుదర్శన సంహితాయాం శ్రీరామచంద్ర సీతా ప్రోత్కం శ్రీ పంచముఖ హనుమత్ కవచం సంపూర్ణం.